Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Sriman Narayaniyam, composed by Melpattur Narayana Bhattadri, who was a great devotee and scholar from Guruvayur, Kerala. Chanting Narayaniyam is believed to provide benefits like deepened spiritual connection with Lord Vishnu, reduced stress, improved mental well-being, a sense of peace and contentment, potential healing from physical ailments, and overall spiritual growth due to the devotional nature of the text, which narrates stories and praises of Lord Vishnu. Dvitiyam Dasakam, that is, form of the Lord. Evam Bhuta Manognata Navasudha Nishyanda Sandohanam Tvadrupam Parachidra Sayanamayam Chetoharam Shunvatam Satyah Prerayate Matim Madayate Romancha Yatyangakam Vyasinchatyapi Sita Bhashpa Visaraihi Ananda Muchodbhavaihi. Evam Bhuta Manognata Navasudha Nishyanda Sandohanam Tvadrupam Parachidra Sayanamayam Chetoharam Shunvatam Satyah Prerayate Matim Madayate Romancha Yatyangakam Vyasinchatyapi Sita Bhashpa Visaraihi Ananda Muchodbhavaihi. Evam bhuta manognata navasudha nishyanda sandohanam tvadrupam parachidra sayanamayam chedoharam shunvatam satyah prerayate matim madayate romanchayatyangakam vyasinchatyam Yapisita Bhashpa Visaraihi Anandamuchodbhavaihi. Evam Bhutatayahi Bhakyabhi Hito Yogassaha Yogadvayat Karma Jnana Mayat Vrushottamataraha Yogishvaraihi Giyate Saundaryaika Rasatmake Tvai Kalu Prema Prakarshatmika Bhaktihi Nishramameva Vishwapurushaihi Labhya Rama Vallabha. Evam Bhutatayahi Bhakyabhi Hito Yogassaha Yogadvayat Karma Jnana Mayat Vrushottamataraha Yogishvaraihi Giyate Saundaryaika Rasatmake Tvai Kalu Prema Prakarshatmika Bhaktihi Nishramameva Vishwapurushaihi Labhya Rama Vallabha. Evam Bhutatayahi Bhakyabhihito Yogassaha Yogadvayat Karma Jnana Mayad Vrushottamataraha Yogishvaraihi Giyate
सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिः निःश्रममेव विश्वपुरुषैः लभ्या रमावल्लभ निष्कामं नियत स्वधर्म चरणं यत् कर्म योगाभिदं तद्दूरेत्य फलं यत् औपनिषद ज्ञानोपलभ्यं पुनः तत्तु अव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मक भक्तिरेव सततं स्वादीयसी श्रेयसी निष्कामं नियत स्वधर्म चरणं यत् कर्म योगाभिदं तद्दूरेत्य फलं यत् औपनिषद ज्ञानोपलभ्यं पुनः तत्तु अव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मक भक्तिरेव सततं स्वादीयसी श्रेयसी निष्कामं नियत स्वधर्मचरणं यत्कर्मयोगाभिदं तद्दूरेत्य फलं यत् औपनिषदज्ञानोपलभ्यं पुनः तत्तु अव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्याया सकराणि कर्मपटलानि आश्चर्य निर्यन्मलाः बोधे भक्तिपते तवापि उचितताम् आयान्ति किं तावता क्लिष्ट्वा तर्कपते परं तव वपुः ब्रह्माख्यम् अन्ये पुनः चित्तार्द्रत्वं कृते विचिन्त्य बहुभिः छिद्यन्ति जन्मान्तरैः अत्याया सकराणि कर्मपटलानि आश्चर्य निर्यन्मलाः बोधे भक्तिपते तवापि उचितताम् आयान्ति किं तावता क्लिष्ट्वा तर्कपते परं तव वपुः ब्रह्माख्यम् अन्ये पुनः चित्तार्द्रत्वं कृते विचिन्त्य बहुभिः छिद्यन्ति जन्मान्तरैः अत्यायासकराणि कर्मपटलानि आचर्य निर्यन्मलाः बोधे भक्तिपते तवापि उचितताम् आयन्ति किं तावता क्लिष्ट्वा तर्कपते परं तव वपुः ब्रह्माख्यम् अन्ये पुनः चित्तार्द्रत्वं कृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथा रसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमल प्रबोध पदवीम् अक्लेशतः तन्वती सद्यः
सिद्धिकरी जयति अयि विभो सैवास्तु मे त्वत्पद प्रेम प्रौढि रसाद्रता द्रुततरं वातालयादीश्वर त्वद्भक्तिस्तु कथा रसामृत झरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमल प्रबोध पदवीम् अक्लेशतः तन्वती सद्यः सिद्धिकरी जयति अयि विभो सैवास्तु मे त्वत्पद प्रेम प्रौढि रसाद्रता द्रुततरं वातालयादीश्वर त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीम् अक्लेशतः तन्वती सद्यः सिद्धिकरी जयति अयि विभो सैवास्तु मे त्वत्पद प्रेम प्रौढिरसाद्रता द्रुततरं वातालयादीश्वर ॐ तत्सदिति श्रीमन्नारायणीये द्वितीयं दशकं समाप्तम् ॐ तत्सदिति श्रीमन्नारायणीये द्वितीयं दशकं समाप्तम् यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्य भावेन रक्ष रक्ष श्रीकृष्ण यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Rama
Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.